देव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। ओम श्री राधा कृष्णाभ्याम नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवते द्वितीये स्कन्धे अथ सप्तमो अध्यायः। ब्रह्मोवाच यत्रोद्यतः क्षितितलोद्धरणाय बिभ्रत् क्रौडीं तनुं सकलयज्ञमयी मनन्तः अन्तर्महार्णव उपागतम् आदिदैत्यं तं दृष्ट्याद्रिमिव वज्रधरो ददार। जातो रुचेर्जनयत् सुयमान् सुयज्ञे आकूत्य सूनुर्मरानथ दक्षिणायां लोकत्रयस्य महती महरद यदार्तिं स्वायम्भुवेन मनुना हरेत्यनुक्तः यज्ञे चकर्दं गृहे द्विजदेवहूत्यां स्त्रीभिः समं नवभिरात्मगतिं स्वमात्रे ऊचे ययात्मशमलं गुणसङ्गपङ्कम् अस्मिन् विधूय कपिलस्य गतिं प्रपेदे अत्रेरपत्यमिभिकाङ्क्षत आह तुष्टो दत्तो मयाहमिति यद् भगवान् सदत्तः यत्पादपङ्कजपरागपवित्रदेहा योगर्धिमा पुरुभयीं यदुहैहयाद्याः तप्तं तपो विविधलोक श्रीश्रक्षया मे आदौ शनात् स्वतपसः स चतुःशनोऽभूत् प्राक्कल्पसम्प्लव विनष्टमिहात्मतत्त्वम् सम्यग् जगाद मुनयो यदचक्षुतात्मन् धर्मस्य दक्ष दुहितर्यजुनिष्ठमूर्त्यां नारायणो नर इति स्वतपः प्रभावः दृष्ट्वात्मनो भगवतो नियमावलोपं देव्यस्त्वनङ्गप्रतना घटितुं न सेकुः कामं दहन्ति कृतिनो ननु रोषदृष्ट्या रोषं दहन्तमुत्ते न दहन्त सह्यं सोऽयं यदन्तर्मलं प्रविशन् बिभेति कामः कथं नु पुनरस्य मनः श्रयेत् विद्धः सपत्न्युदितपत्रिभिरन्ति राज्ञो बालोऽपि सन्नुपगतस्तपसे वनानि तस्मादात् ध्रुवगतिं गृह्णते प्रसन्नो दिव्याः स्तुवन्ति मुनयो यदुपर्यधस्तात् यद्वेनमुत्पथगतं द्विजवाक्यवज्र विप्लुष्टपौरुषभगं निरये पतन्तं त्रात्वार्थितो जगति पुत्रपदं चलेभे दुग्धावशूनि वसुधा सकलानियेन नाभिरसावृषभ आश सुदेवि सूनुर्यो वै चचार समदृग जडयोगचर्यां यत्पारमहंस्यमृषयः पद्मामनन्ति स्वस्थः प्रशान्तकर्णः परिमुक्तसङ्गः सत्रे ममास भगवान् हयशिरसाथो साक्षात् स यज्ञपुरुषस्तपनीयवर्णः छन्दोमयो मखमयो अखिलदेवतात्मा वाचो बभूवुरुषतिः श्वसतोऽस्य नस्तः मत्स्यो युगान्तसमये मनुनोपलब्धः क्षोणीमयो निखिलजीव निकायकेतः विश्रंसितानुरुभये सलिले मुखान्मे आदाय तत्र विजहार हवेदमार्गान् क्षीरो दधाव मरदान् वयूथपाना मुन्मथ
मुन्मथनताम् अमृत लब्धे आदिदेवः पृष्ठेन कच्छप वपुर्विदधार गोत्रं निद्राक्षरोद्रिपरिवर्त कषाणकण्डुः त्रैविष्टपोरुभयः सर्नसिंहरूपं कृत्वा भ्रमद्भ्रकुटी दृष्टकरालवक्त्रं दैत्येन्द्रमाशु गदयाभिपतन्तमारात् दूरौ निपात्य विददार नखैः स्फुरन्तम् अन्तः शरस्य युरुबलेन पदे गृहीतो ग्राहेण यूथपतिरम्बुजहस्त आर्तः आहेदमादिपुरुषाखिल लोकनाथ तीर्थश्रवः श्रवण मङ्गलनामधेय श्रुत्वा हरिस्तमरणार्थिनं प्रमेय चक्रायुधः पतगराज भुजाधिरूढः चक्रेण नक्रवदनं विनिपाट्य तस्माद् धस्ते प्रगृह्य भगवान् कृपयोज्जहार जायान् गुणैर्वरजोऽप्यदिते सुतानां लोकान् विचक्रम् इमान् यदथाधियज्ञः क्षमां वामनेन जग्रहे त्रिपदच्छलेन यच्चामृते पथि चरन् प्रभुभिर्न चाल्यः नार्थो बलेरयम् उरुक्रमपादशौचम् आपः शिखाधृतवतो विबुधाधिपत्यम् यो वै प्रतिश्रुतमृतेन चिकीर्षदन्याद् आत्मानमङ्गशिरसा हरये भीमेने तुभ्यं च नारद भृशं भगवान् विवृद्ध भावेन साधु परितुष्ट उवाच योगं ज्ञानं च भागवतम् आत्मसतत्वदीपं यद्वासुदेव शरणा विदुरञ्जशैव चक्रं च देव्यै विहितं दशसु स्वतेजो मन्वन्तरेषु मनुवंशधरो बिभर्ति दृष्टेषु राजसु दमं व्यदधात् स्वकीर्ति सत्ये त्रिपृष्ठ उशतीं प्रथयश्चरित्रैः धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिर्नाम्नानृणां पुरुरुजां रुज आसुहन्ति यज्ञे च भागं मृतायुर्वावरुन्ध आयुश्च वेदम् अनुशात्य वतीर्य लोके छत्रं क्षयाय विधिनोपभृतं महात्मा ब्रह्मधृगुज्झितपथं नरकार्तिलिप्सु उद्यन्त साववनिकण्टकम् उग्रवीर्यः स्त्रः त्रिः सप्तकृत्व उरुधार परश्वधेन अस्मत्प्रसाद सुमुखः कलया कलेश इक्ष्वाकुवंश अवतीर्य गुरोर्निदेशे तिष्ठन् वनं सदयितानुज आविवेश यस्मिन् विरुध्य दशकन्धर आर्तिमार्च्छत् यस्मा अदादु दधिरूढ भयाङ्गवेपो मार्गं सपद्यरिपुरं हरवददिधक्षोः दूरे श्रहिन्मथित रोषशुषोण दृष्ट्या तातप्यमानमकरोरगन्नक्रचक्रः वक्षः स्थल स्पर्श रुग्णमहेन्द्रवाह दन्तैर्विडम्बितक कुब्जुस ऊढहासं सद्यो सुभिः सह विनेष्यति दारहर्तुर्विस्फुर्तिर्
विस्फूर्जितैर्धनुष उच्चरतोऽधिसैन्यैः भूमेः सुरेतरबरूथ विमर्दितायाः क्लेशव्याय कलया सितकृष्णकेशः जातः करिष्यति जनान् उपलक्ष्य मार्गः कर्माणि चात्ममहिमोपनिबन्धनानि तोकेन जीवहरणं यदुलौकिकायाः त्रैमासिकस्य च पदा सकटोपवृत्तः यदृङ्गतान्तर्गतेन दिविष्प्रशोर्वा उन्मूलनं त्विरथार्जुनयोर्न भाव्यम् यद वै व्रजे व्रजपशून् विशतोऽयपीथान् पालास्त्वजीव यदनुग्रह दृष्टिवृष्ट्या अच्छुद्धये अतिविषय वीर्यविलोलजिह्व मुच्चाटयस्य दुर्गं विहिरन् हृदिन्यां तत्कर्म दिव्यमिव यन्निशि निस्सयानं दावाग्निना शुचिवने परिदह्यमाने उन्निष्यति व्रजमतो अवसितान्तकालं नेत्रे पिधाय सबलो अनधिगम्य वीर्यः गृह्णीत यदुपबन्धं मुष्यमाता सुलभं सुतस्य नातु तदमुष्यमाति यज्रम्भतोष्य वदने भुवनानि गोपी संवीक्ष्य शङ्कितमनाः प्रतिबोधितासीत् नन्दं च मोक्ष्यति भयाद् वरुणस्य पाशाद् गोपान् बिलेषु पिहितान् मयसूनुना च अहन्याप्रतं निशि शयनामतिश्रमेण अहन्याप्रतं निशि स्यान्मतिश्रमेण लोकं विकुण्ठमुपनेष्यति गोकुलम् स्म गोपैर्मखे प्रतिहते व्रजविप्लवाय देवेऽभिवर्षति पशून् कृपयारिरक्षुः धर्तोच्छिलेन्द्रमिव सप्तदिनानि सप्त वर्षो महीद्रमन घैककरे सलीलम् क्रीडन् वने निशि निशाकर रश्मिगौर्यां रासोन्मुखः कल्पदायत मूर्छितेन उद्दीपितस्मररुजां भ्रद्वधूनां हर्तुर्हरेष्यति शिरो धनदानुगस्य ये चाप्रलम्बे खरदर्दुर्केश्यरिष्ट मल्लेभ कंस यवनाः कुजपौण्ड्रकाद्याः अन्ये च शाल्वकपिबल्व लदन्तवक्त्र अन्ये च शाल्वकपिबल्वल दन्तवक्त्र सप्तोक्षशम्बरविदुरथ रुक्मिमुख्याः ये वाम्रधे समितिशालिन आत्तचापाः काम्बोज मत्स्य कुरु कैकेय संजयाद्याः यास्यन्ते दर्शनमलं बलपार्थ भीम व्याजाह्वयेन हरिणा निलयं तदीयं कालेन मीलितधियां वमृष्य नृणां स्तोकायुषां स्वनिगमो वत दूरपारः आविर्हितस्वनुयुगं सहि सत्यवत्यां वेदद्रुमं विटपशो विभजिष्यति यं स्म देवद्विषां निगम वर्तमनि निष्ठितानां पूर्भिर्मयेन विहिताभिर्दृश्यतुर्भिः लोकान् घ्नतां मतिविमोह मतिप्रलोभं वेषं विधाय बहु भाष्यत औपधर्म्यम् यर्ह्यालयेष्वपि सतां न हरेः कथाः स्युः पाखण्डिनो द्विजजना वृषलान्नृदेवाः स्वाहा स्वधा वषड् इति स्म गिरो न यत्र
शास्ता भविष्यति कलेर्भगवान् युगान्ते सर्गे तपोमृषयो नौ ये प्रजेशाः स्थाने च धर्ममखमन्वं रावणीशा अन्ते त्वधर्महरमन्यो वशासुराद्याः माया विभूतय इमाः पुरुषशक्तिभाजः विष्णोर्नु वीर्यगणनां कतमोर्हति है यः पार्थिवान्यपि कविर्बिममे रजांसि चस्कम्भयः स्वरं हंसास्खलिता त्रिपृष्ठं यस्मात्रिशाम्य सदनाद उरुकम्पयानं नान्तं वेदाम्य हममि मुनियोऽग्रजास्ते मायाबलस्य पुरुषस्य कुतो परेये गायन् गुणान् दशशतानन् आदिदेवः शेषोऽधुनापि समवस्यति नास्य पारम् येषां स एव भगवान् दैयेदनन्तः सर्वात्मनाश्रितपदो यदि निर्व्यलीकं ते दुस्तरामिति तरन्ति च देवमायां नैषां ममाहमिति धीः स्वस्रगालभक्षे वेदाहमङ्गपरमस्य हि योगमायां योऽयं भवश्च भगवानथ दैत्यवर्यः पत्नी मनोसा च मनुश्च तदात्मजाश्च प्राचीनबर्हिरिङ्भुरङ्ग उत ध्रुवश्च इक्ष्वाकुलैर्मुचुकुन्द विदेहगाधिर्रघ्वम्बरीशसगरा ज्ञानाहुषाद्याः मान्धात्रलर्क शतधन्व अनुरन्ति देवा मान्धात्रलर्क शतधन्व अनुरन्ति देवा देवव्रतो बलिर्मूर्तर्योद्दिलीपः सौवर्युतङ्क शिविदेवल पिप्पलाद सारस्वतोद्धव पराशर भूरिषेणाः येन्ये विभीषण हनुमदुपेन्द्रदत्त पार्थाष्टिसेन विदुर श्रुतदेववर्याः ते वै विन्दत्यति तरन्ति च देवमायां स्त्रीशूद्रहूणशबरा अपि पापजीवाः यद्यद्भुतक्रमपरायणशीलशिक्षा तिर्यग्जना अपि किमु श्रुतधारणाये शश्वत्प्रशान्तम् अभयं प्रतिबोधमात्रं शुद्धं समं सदसतः परमात्मतत्त्वं शब्दो न यत्र पुरुकारकवान् क्रियार्थो मायापरत्यभिमुखे च विलज्जमानः तद्वै पदं भगवतः परमस्य पुंसो ब्रह्मेति यद् विदुर्जष्ट्र सुखं विशोकं सद्रयङ्ग नियम्य यतयोऽयं कर्तेहेतिं जह्युः स्वराडिव निपानखनित्रमिन्द्रः सश्रेयसामपि विभुर्भगवान् यतोष्ये भावस्वभावविहितस्य सतः प्रसिद्धिः देहे स्वधातुविगमेनु विशीर्यमाणे व्योमेव तत्र पुरुषो न विशीर्यते तेजः सोऽयं ते विहितस्तात् भगवान् विश्वभावनः समासेन हरेर्नान्यद् अन्यस्मात् सदसच्चयत्
सोऽयं ते विहितस्तात् भगवान् विस्वभावनः समासेन हरेर्नान्यद् अन्यस्मात् सदसच्चयत् इदं भागवतं नाम यन्मे भगवतोदितं संग्रहोऽयं विभूतीनां त्वमेतद् विपुलीकुरु यथा हरौ भगवती नृणां भक्तिर्भविष्यति सर्वात्मन्यखिलाधारे इति संकल्प्य वर्णय मायां वर्णयतो मुष्ये ईश्वरस्यानुमोदितः शृण्वतः श्रद्धया नित्यं माययात्मात्मानं मुह्यति। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीये स्कन्धे ब्रह्मनारद संवादे सप्तमो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविंदम तुभ्यमेव समर्पयेत्। श्री सुखदेव जी महाराज की जय। अपने गुरु माता पिता की जय। व्यास जी महाराज की जय। संत समाज की जय। जय जय श्री सीताराम। जय जय श्री राधे। जो भी गलतियाँ हो गई हों संस्कृत पढ़ने में उसे क्षमा करिएगा।